नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिःसृतः। गतदिने तत्र सिद्धः इति विषये चर्चा क्रियमाणा आसीत्। सिद्धः इति इत्यत्र अष्टसिद्धयः 8 सिद्धियों के बारे में कहा जाता है। पुनः सिद्धः इत्युक्ते बहुविध अर्थान् वयं दृष्टवन्तः। श्रूयते खलु? आम श्रूयते। सिद्धः इत्युक्ते देवयोनिविशेषः इत्येकं दृष्टम्। कोई एक देवयोनि है, प्रसिद्धः ऐसा भी अर्थ है। और सिद्धः इत्युक्ते अर्थसिद्धः, सर्वार्थसिद्धः इति लक्ष्मणाय तत्र सिद्धार्थः इति सिद्धार्थः इति सिद्धार्थ एतत् शब्दमपि तत्र दृष्टवन्तः। पुनः सिद्धः कथं भवेत्, पुनः मन्त्रसिद्धिः इत्येवं विषये किञ्चित् पठ्यमानमासीत्। मंत्रसिद्धि के बारे में कुछ पढ़ रहे थे। इत्युक्ते सिद्ध शब्दस्य प्रयोगः कुत्र कुत्र अस्ति, कथं कथम् अस्ति, भिन्न भिन्न रूपेण कुत्र प्रयुक्तमस्ति इति वयं तत्र शब्दे एव अर्थः सन्निहितः अस्ति। शब्द में ही अर्थ है। तर्हि वयम् अधुना अर्थं पश्यामः चेत् एकमेव अस्ति, परमात्मा इति। तत्र नामानि सन्ति, किन्तु सर्वेषां शब्दानाम् एकः एव अर्थमस्ति, एक एव अर्थं। तर्हि तस्यैव अवगमनार्थं वयं प्रयासं कुर्वन्तः स्मः। अतः सिद्धशब्दः भिन्नभिन्नरूपेण कथं प्रयुक्तः इति दृष्ट्वा तत्र किं समानमस्ति इति दृष्ट्वा गच्छामः। तर्हि गतदिने तत्र सिद्धशब्दस्य विषये ध्यायेच्च देवतान् ओ कण्ठदेशे ततो मन्त्रः। अत्र मन्त्रस्य सिद्धिः स्याद्रोधनं तस्य कारयेत्। अस्तु। यन्त्र अपि सिद्ध हाँ। भवति खलु। यन्त्र यंत्र। यन्त्र एवं देवी यन्त्र अथवा तो एवं हाँ, सूर्ययन्त्र एवमपि सिद्ध भवति खलु। सिद्ध एवं इति सिद्ध प्रयोगः श्रूयते। हाँ हाँ अहं तद्विषये अधिकं न जानामि। तन्मा भ्रमणं वायुर् दहनान्तं क्रमात् कुर्यात् ततः सिद्धो भवेन्मनुः इति। भ्रामणं, तत्र भ्रामणं दाहनम् इति किमपि, दहनान्तं क्रमं कुर्यात्। भ्रामणम् इति विषये किञ्चित् पठितमासीत्। क्षीराज्यमधुतोयानां मध्ये तल्लिखितं भवेत् इति पर्यन्तं दृष्टमासीत्। अग्रे पश्यामः। पूजनात् जपनात् होमात् भ्रामितः सिद्धिदो भवेत्। पूजन से, जपन से, होम से भ्रामितः, ऐसे भ्रमण, हाथ से भ्रमण करके लिखना एवं किमपि अत्र अस्ति। सम्यक् न सिद्धिदो भवेत्। भ्रामितो यदि न सिद्ध न सिद्धि स्यात्, भ्रामितो यदि न सिद्धि स्यात्, सिद्धि नहीं होगा तो रोधनम तस्य कारयेत्, रोधन करवाना चाहिए। सारस्वतेन बीजेन संपुटीकृत्य संजपेत्। सारस्वतेन बीजेन, कोई सारस्वत बीज है। सारस्वतम नाम किम अहं न जानामि। किमपि कमल दलम् इति, कमलदलस्य बीजं वा अहं न जानामि। कमल कमलेषु कमलस्य बीजं भवति खलु, कमल के बीज होते हैं, वो है क्या, अहं न जानामि। सारस्वतेन बीजेन संपुटीकृत्य संजपेत, उसको
इकट्ठा करके जप करना चाहिए। एवं वृद्धे भवेत् सिद्धो, एवं क्रियते चेदपि सिद्धो न भवेति, न चेत एवं वृद्धे भवेत् सिद्धो, ऐसे एवं क्रियते चेत सिद्धः भवेत्, न चेत तद्वशी कुरु, न चेदेतद्वशी कुरु। अलक्त अलक्तचन्दनं काष्ठं हरिद्रामादनं शिला, अलक्तचन्दनं काष्ठं हरिद्रामादनं शिला, एतैस्तु मन्त्रमालिख्य भूर्जपत्रे सुशोभने, किमपि भूर्जपत्रे मन्त्रं लेखनीयम्। किन्तु अहं तु श्रुतवान् मन्त्रस्य लेखनं न कर्तव्यम् इति एकत्र, अत्र लेखनीयम् इति अस्ति। किमपि तत्र न लेखनीयम् इत्यत्र किमर्थं ते तथा वदन्ति, अत्र लेखनीयम् इत्यत्र किमर्थम् एवं वदन्ति इत्यादि विचिन्त्य पश्यामः चेत् ज्ञायते किमर्थं द्वयमपि उच्यते इति। आम् अलक्तचन्दनं काष्ठ आम् किमर्थं न लेखनीयम् एतत् यथा बहु किमर्थं मन्त्रं तु, मन्त्रम् इति शब्दस्य अर्थः मन्यते, मननं भवति इति, मनसः अन्तः। पुनः मन्त्रम् इति शब्दस्य अर्थः रहस्यम् इत्यपि अस्ति। यदि तत् लेखनं किमर्थं क्रियते, लेखनेन प्रकाशितः भवति, तदा मन्त्रस्य मन्त्रत्वं न भवति। पुनः मन्त्रं प्रकाशयन्ति चेत् क्लेशः भवति इति मन्त्रज्ञाः वदन्ति। यथा मन्त्रं केवलं कर्णद्वये एव अथवा पञ्चमकर्णे न गन्तव्यम् इति। यथा प्रथमकर्णं यः वदति तस्य द्वयं कर्णं, यः शृणोति तस्य कर्णद्वयं, पञ्चमकर्णे यदि गच्छति तर्हि तत्र मन्त्रस्य मन्त्रत्वं तदा न भवति इति। इत्युक्ते मन्त्रं यत् फलं दातव्यं तन्न ददाति इति, त्रयाणां कृते अपि, तीनों को भी। आम् एवं तर्हि यदि एवं किमपि उच्यते तर्हि तद्विषये विचिन्त्य वक्तव्यम्। सम्पुटि एवं वृद्धे भवेत् सिद्धो, पुनः किमर्थं लेखनीयम् इति वदन्ति, तदपि किञ्चित् तत्रापि नियमं वदन्ति, एतेनैव एवं लेखनीयम् इति। अलक्तचन्दनं नाम प्रायशः तथा गाढं तस्य वर्णः न भवेत्। काष्ठं हरिद्रा मादनं शिला, एतैस्तु मन्त्रमालक्ष्य भूर्जपत्रे सुशोभने, धार्यकण्ठे धार्यकण्ठे भवेत् सिद्धः, पीडनं वास्य कारयेत्, अकण्ठे भवेत् सिद्धः। किमपि धार्यकण्ठे इत्युक्ते अहं न जानामि। अधरोत्तरयोगेन पदानि परिजप्य वै, अधर उत्तरयोगेन ध्यायेच्च देवतां तद्वत्, अधरोत्तररूपिणीं विद्यामादित्यदुग्धेन लिखित्वा, विद्याम् आदित्य आदित्यदुग्धेन लिखित्वा क्रम्य चाङ्घ्रिण, तथा भूतेन मंत्रेण होमः कार्यो दिने दिने। वैसे कोई लिख कर उस मंत्र से होम दिन दिन करना चाहिए, एवं क्योंकि अस्ति। पीडितो लज्जयाविष्टः सिद्धस्यादथ पोषयेत्, बालायन्त्रितयं बीजम् आद्यन्ते तस्य योजयेत्, गोक्षीरमधुनी मधुनालिख्य मधुना आलिख्य, गोक्षीरमधुना आलिख्य विद्यां पाणौ विभावयेत्, पोषितोऽयं भवेत् सिद्धो, न चेत् कुर्वीत शोषणम्। द्वाभ्यां तु वायुबीजाभ्यां मन्त्रं कुर्याद् विदर्भिन्नम्, एषा विद्या गले धार्या लिखित्वा वरभस्मना। किमपि विविध तत्र किमपि विषयाः सन्ति, केवलं
किञ्चित् किं किम् अस्ति, कुत्र कुत्र किं किं लिखितमस्ति इति एकवारम् अध्ययनं भवति इति कारणात् पठन् अस्मि। प्रायशः तथा अधिकं जायमानं स्यात्, बहुत विषये अनुपयुक्तम् इति भासेत। शोषितोऽपि न सिद्धः स्यात्, दहनीयो अग्निबीजतः अग्नेयने अग्नेयेने तु बीजेन मन्त्रस्यैकैकमक्षरम् आग्नेयै आग्नेयेन तु बीजेन आद्यन्तमध्य ऊर्ध्वं च योजयेद्धाह कर्मणि ब्रह्मवृक्षस्य तैलेन मन्त्रमालिख्य धारयेत् कंठदेशे ततो मन्त्रः सिद्धः स्यात् शङ्करोदितम् इत्येतत् कथितं सम्यक् केवलं तव भक्तितः एकेनैव कृतार्थः स्याद् बहुभिः किं सुव्रते इति तन्त्रसारः इति किमपि अस्ति। तन्त्रसारे एवम् अस्ति। सिद्धि इत्युक्ते ईश्वरेण एवं किमपि उक्तम् इति अत्र कोशे दत्तमस्ति। सिद्धि विशिष्टः स च चतुस्त्रिंशद्विधः। सिद्धि विशिष्ट 24 विध का सिद्धि है। यथा चतुस्त्रिंशद्विधः सिद्धः सर्वकर्मोपकारकः, सारे कर्मों के लिए उपकारक 24 प्रकार के सिद्धि है। तमुपैति स्वयं सिद्धम भक्तस्तम नैव वांछति। तमुपैति स्वयं सिद्धम भक्तस्तम नैव वांछति। उसके पास ये सिद्धियां आता है, स्वयं वो आते हैं, भक्तस्तम भक्त को आते हैं, नैव वांछति सः न वांछति चेदपि आगच्छन्ति इति किमपि अर्थः स्यात्। द्वात्रिंशद्विधं द्वात्रिंशद्विधं सिद्धं सर्वसाधन कारणम, सारे साधन के कारण है। सारे प्रकार, सभी प्रकार के इंस्ट्रूमेंट के साधनों के मूल यही है। मन मुखात श्रूयताम नंदा सिद्ध मंत्रम ग्रहण च, सिद्ध मंत्रम ग्रहण च अणिमा लघिमा प्राप्ति प्रकाम्य महिमा तथा ईशित्वांच वशित्वांच तथा कामा तथा कामावसायिका दूरश्रवण में वेति, दूरश्रवण में वेति परकाय्य प्रवेशनम मनोवायित्व में वेति सर्वज्ञत्वम अभीप्सितम वह्निस्तंभम जलस्तंभम चिरजीवित्वमेव वा वायुस्तंभम क्षुत्पिपासा निद्रास्तंभ नमेव वा निद्रास्तंभनमेव च कायव्यूहञ्च वाक्सिद्धं मृतानयन मृतानयनमीप्सितं मृतानयनमीप्सितं सृष्टीनां कारणञ्चैव प्रा प्राणाकर्षणमेव च प्राणानाञ्च प्रदानञ्च लोभादीनाञ्च स्तम्भनम् इन्द्रियाणां स्तम्भनञ्च बुद्धिस्तम्भनमेव च इति ब्रह्मवैवर्ते कृष्ण जन्मखंडे अस्ति। कृष्ण जन्मखंड में ब्रह्मवैवर्त पुराणे एवं अस्ति इति। इत्युक्ते कति चतुर्विंशति प्रकारकाः सिद्धयः के सन्ति इति। तत्र अणिमा इति विषये तत्र अणुभावः इति चिन्तयामि। अणु जैसा हो जाना अणिमा। लघिमा इत्युक्ते हल्का हो जाना। अणिमा इत्युक्ते किञ्चित् बहु तस्य स्थानं बहु विस्तारः अस्ति,
सः केवलं बहु लघु भविष्यति इति, बहुत छोटा बन जाना। यथा अधुना गजाकारेण अस्ति, सः पिपीलिकाकारेण भविष्यति इति। इत्येवम् अणिमा इति सिद्धिः एवम् उच्यते इति स्मरामि। किञ्चित् दोषः भवति चेत् परिष्कारः करणीयः सम्यक् अध्ययनं कृत्वा। लघिमा इत्युक्ते अहं चिन्तयामि एतत् किञ्चित् वेट्, बहु वेट् अस्ति, यथा सुवर्णवत् भारः, किमपि सुवर्णभारः अस्ति, सः सुवर्णवत् भारः यः अथवा सुवर्णं त्यजामः, किञ्चित् 10 केजि ऐरन् किमपि अस्ति, तदेव सेम् सर्वं समानं भवति, तत्तु 1 ग्राम् काटन् सदृशं भवितुम् अर्हति इति लघिमा इति सिद्धिः। एतत् सर्वं यदा पठामः, अरे एतत् तु कदापि न दृष्टम्, अथवा कस्मै अपि पृच्छामः, किसी को पूछते हैं तो वो कहानी सुनाता, हम एक को देखे थे, उसने ऐसा सब कुछ किया था। इत्युक्ते प्रत्यक्षरूपेण कोऽपि एवं न लब्धः इति भासते। अथवा यदि कश्चन वदति प्रत्यक्षरूपेण अहं दृष्टवान् कश्चन एवं चमत्कारं करोति, एवं एतत् करोति इति, सः बहु कान्फिडेन्स् मध्ये सः वदति, अ, एवं किमपि, तर्हि अस्माकं मनसि विश्वासः न भवति। तर्हि एवम् अस्माकं मनस्थितिः अस्ति। किन्तु वयं तु अन्ते सर्वान्ते पश्यामः चेत् अज्ञानिनः सृष्ट्यां किं किं भवति इति ज्ञातुं तु वयम् असमर्थाः। एतत् सर्वं नास्ति इत्यपि निर्णयं करणं मूर्खत्वम् इत्यपि अहं चिन्तयामि। अस्ति इति निर्णयं कर्तुम् अस्माकं कृते पर्याप्तप्रमाणानि न लब्धानि इत्यपि यदि अस्ति, एतत् सर्वं मणिमा यदि सिद्धयः सन्ति इत्यत्र प्रत्यक्षज्ञानमपि नास्ति, अथवा किमपि प्रमाणं न लभ्यते इति अस्ति चेदपि, प्रमाण नहीं मिलता है एवं अस्ति चेदपि, न भवति इति वक्तुमपि किमपि तत्र सर्वान्तिमं प्रमाणम् इति नास्ति, न भवति इति वक्तुम्। तदपि साधयितुं न शक्नुमः इत्येव चिन्तयामः। तर्हि यदि एतत् सर्वं नास्ति इति चिन्तनं मूर्खत्वम् इत्येव अहं चिन्तयामि। अस्ति अस्ति वा न वा, किन्तु एतादृशशब्दान् किमर्थं वदन्ति? एतादृशविषयाः मनुष्यस्य बुद्धौ किमर्थम् आगतम् इत्यादि वयम् अवलोकयामः चेत्, अथवा सर्वत्र एवम् एतादृशविषये वार्ताः भवन्ति, पुनः एतादृशविषये यथा अणिमा लघिमा इत्यादि विषये पुनः एतत् न संभवति सृष्ट्याम् इत्यपि नियमः नास्ति। ऐसे सब कुछ संभव नहीं होना चाहिए, ऐसे तो नियम नहीं है सृष्टि में। यथा सूर्यः विना हस्तेन ग्रहणं कृत्वा पृथिवीं गृह्णाति, बिना हाथ से सूर्य पृथ्वी को यदि ग्रहण कर सकता है हाथ के बिना, अथवा चंद्रमा विना किमपि किम रस्सी रस्सी के बिना पृथ्वी के चक्कर कर सकता है यदि कर्तुं शक्नोति। एतादृश पुनः विना किमपि अ, इन्द्रियेण अहम् अत्रैव वार्तां करोमि, भवती तत्र शृणोति, विना तत्र मम फिजिकल अस्तित्वं, तत्र शारीरिकम् अस्तित्वं विना केवलम् एकस्मिन् यन्त्रे मम सर्वविध तत्र संभावित किमपि ध्वनि तत्र व्यवस्थां कृत्वा तत्र मम ध्वनिः तत्र आगच्छेत् इत्यपि व्यवस्था कृता अस्ति। अ? तर्हि एतत् सर्वं यदि सम्भवति, तर्हि एतदपि किमर्थं न सम्भवति इत्यपि प्रश्नः उदेति। तर्हि एतत् सर्वम् उच्यते, शास्त्राणि यदा किमपि वदन्ति,
एवमेव मनोरञ्जनमस्ति अथवा सर्वेपि शृण्वन्ति अथवा एतत् अद्भुतमस्ति इति सर्वेपि पठन्ति। यथा एकं शार्ट् फ़िल्म् अथवा एकं किमपि मूवी क्रियते चेदपि कोटिकोटिशः तत्र दृष्ट्वा अद्भुतं भासते इति कारणेन बहवः जनाः पश्यन्तु एतदद्भुतम्, एतस्य सुरसम् आस्वादयन्तु इति यथा कुर्वन्ति चलच्चित्रस्य निर्माणं, तथा तु शास्त्राणां प्रवृत्तिः तथा नास्ति। अ, तर्हि अङ्गीकारः यदि कर्तुं मनः सिद्धः नास्ति चेदपि प्रतिकारः कर्तुं किमर्थं सिद्धः भवेत्? अंगीकार से करने के लिए मन सिद्ध नहीं है तो इन सब को उसको प्रतिकार भी नहीं करना चाहिए। एवं नास्ति इति न वक्तव्यम्। किमर्थं लाजिकली तो भवान् भवतः मनः चिन्तयति एतत् सर्वं न भवति इति। लॉजिकली एव पश्यतु, एतत् न भवति इत्यपि नास्ति, ये नहीं होगा ऐसा भी नहीं है। तर्हि अणिमा लघिमा प्राप्तिः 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 इत्युक्ते यत्किमपि इच्छामः तत् प्राप्नुमः इति वा? अहं न जानामि प्राप्तिः इति सिद्धिः कः अर्थः? प्रकाम्यः महिमा इत्युक्ते बड़ा होना, महिमा प्रकाम्यः। तथा ईशित्वम् इत्युक्ते अधिकारित्वम् इति। किमपि वशित्वं, वश में लाना। तथा काम कामावसायिना कामावसायिता अवसायिता, अहं न जानामि, काम को कम कर देना, एवं किमपि स्यात्। दूरश्रवणं, दूर से सुनना। दूरश्रवणं नाम विना किमपि साधनेन, एवं दूरश्रवणम् एवेति। परकाय प्रवेशनम, दूसरे काय में प्रवेश करना। इत्युक्ते कथं प्रविशति, कः प्रविशति काये इत्यादि प्रश्नाः भवेन्ति। किन्तु एवम् अस्ति इति उच्यमानम् अस्ति, यहाँ कहा गया है। मनोवायित्वमेवेति, मनोवायित्वं मनसः मनः यत्र इच्छामः तत्र नीत्वा गमनम्। अ, इत्युक्ते सम्यक् रूपेण यथा तथैव अनुभवः यथा भवेत् वैसे ही अनुभव होना चाहिए, वैसे हर जगह ले जाना। एवं किमपि सर्वज्ञत्वं, सब कुछ जानने का सामर्थ्य। अभीप्सितं सर्वं ज्ञातुं सामर्थ्यम, जो भी इच्छा है वो सब कुछ जानने का सामर्थ्य। त्रिकल वह्नि ज्ञान स्तंभम, हाँ? त्रिकल ज्ञानमपि वक्तुं शक्नुमः खलु? हाँ, त्रिकल ज्ञान वह्नि स्तंभम इत्युक्ते अग्नौ गत्वापि किमपि हानिः न भवति शरीरस्य इति। वह्नि स्तंभम जलस्तंभम, जले स्थित्वापि तस्य श्वासबन्धनेन तस्य पुनः शरीरस्य हानिः न भवति। जले बहुकालं तिष्ठामः चेत् किं भवति, शरीरस्य अन्तः जलं सर्वं प्रविश्य शरीरमेव तत्र निष्कार्यं कुर्वन्ति। अथवा शरीरे बहु जलं प्रविश्य अस्माकं शरीरं, चर्म, हृदादि एते अ, उपकरणानि शरीरस्य अङ्गाङ्गानि तत्र तस्य स्वरूपमेव नाशयन्ति। एवं कार्यं नष्टं भवति, किन्तु जलस्तम्भनम् इति किमपि अस्ति, तेन किमपि न भवति इति। चिरजीवित्वमेव च, चिरकालं जीवनं कर्तुं सामर्थ्यम् इति। चिरम् इत्युक्ते शाश्वतम् इति न, बहुकालं, चिरकालम् इत्युक्ते बहुकालम् इत्यर्थः। वायुस्तम्भं वायुस्तंभम, पुनः क्षुत् पिपासादि निद्रास्तंभम। क्षुत् पिपासा इत्युक्ते बुभुक्षा, पिपासा इत्यादि। पुनः पिपासा, निद्रास्तंभम, निद्रा को कंट्रोल करना, विना निद्रया दश पंचदश। अर्जुनस्य खलु अर्जुनस्य अर्जुनस्य आसीदिति श्रूयते। गुडासम् एवं गुडाकेशः इति तस्य कारणञ्चैव प्राणाकर्षण, कारणञ्चैव सृष्टिन काव्यव्यूह कायव्यूह कायिकव्यूह वाक्सिद्धं मृतानामीप्सितं,
मृतानाय मृतान मृतानयनमीप्सितम्। ओ मृतानयनमीप्सितम् इत्युक्ते यस्य नयनं मृतमस्ति, यस्य नयनं न दृश्यते, तस्य दर्शनम् इत्यादि किमपि स्यात्। अहं सम्यक् न वदन् अस्मि इति स्पष्टतया वदामि। न सम्यक् न वदन् अस्मि चेत् यदा पठामः अग्रे निर्णयकरणात् पूर्वम् अवलोक्य तद्विषये विचिन्त्य निर्णयं कर्तव्यम् इति तात्पर्यम्। सृष्टीनां कारणञ्चैव, सृष्टियों के कारण को ज्ञाना, प्राणाकर्षणमेव च, प्राण के आकर्षण करना, प्राणानांच प्रदानांच लोभादीनांच स्तंभनम, प्राणानां स्तंभनम, प्राणों का स्तंभन करना, यथा प्राण प्राण व्यान उदान इत्यादि न श्वासोच्छ्वासादि। पुनः शरीरे यद्यत् कार्यं भवति तस्य स्तंभनम, प्रदानञ्च प्राणानांच प्रदानञ्च, प्राण को देना, यथा जीवन नष्टमस्ति तत्र प्रदानम् इति किमपि। पुनः एतत् प्राणानां प्रदानम् इति यत्र उच्यते, किन्तु एतत्तु न दृश्यते, यः मरणं प्राप्नोति तस्य जीवनं कथं भवति इत्यादि। पुनः बुद्धस्य कथा अपि श्रूयते, तिलं स्वीकृत्य आगच्छतु यस्मिन् गृहे मरणं न जातम् इत्युक्ते सर्वेषां मरणं भवति इत्येतत् तु निश्चितं, किन्तु मृतशरीरे अपि प्राणप्रदानं कृतम् इति तत्र महाभारतादिषु, तत्र रामायणे नास्ति। कृष्णः एतस्य सान्दीपनी इति अस्ति खलु, तस्य गुरुदक्षिणा पृच्छति। सः सान्दीपनी गुरुदक्षिणां किमर्थम् इति मास्तु इत्येव चिन्तयति, किन्तु सः एतत्तु कर्तव्यमस्ति इति यदा चिन्तयति श्रीकृष्णः, तदा गुरुमाता किमपि पृच्छति, कमपि जीवितं करोतु इति, तदा कृष्णः जीवं ददाति इत्येवं कुत्रापि श्रूयते। एतदपि कथं प्राणप्रदानम् इति आधुनिककाले अपि केचन प्रयासं कुर्वन्तः सन्ति। एतत् मृतशरीरं यदस्ति मानवानां, मृतशरीरम् इत्युक्ते तस्य शरीरं संरक्षणं कृत्वा सम्यग् रूपेण स्थापितमस्ति, तस्य उपयोगः अग्रे भवतु, कथञ्चित् तत्र जीवारोपणं भवति वा इत्येवं प्रयोगाः क्रियन्ते इति अहं श्रुतवान्। आधुनिके काले केचन विज्ञानछात्राणाम्, अथवा छात्राः इति किमर्थं वदामि, सर्वेपि विज्ञानिनः छात्राः एव, सारे विज्ञानी, आधुनिक विज्ञानी जो हैं वो सीख रहे हैं। ते तो एवं न सन्ति, ज्ञान विज्ञान तृप्तात्मा इति यह शब्दः अस्ति, जो ज्ञान विज्ञान तृप्तात्मा ऐसा शब्द है, ज्ञान और विज्ञान से वो तृप्त हो गए, मतलब तेषां संपन्नम, ज्ञानम संपन्नम, ज्ञान संपन्न हो गए, ज्ञान के फल मिल गया या ज्ञान मिल गया, ज्ञानम लब्धम, विज्ञानम लब्धम, तेन ते तृप्ताः, वो भी तृप्त है। इत्युक्ते इतोपि जिज्ञासा नास्ति, और भी जानने की इच्छा नहीं है, किं सर्वं ज्ञातम् इति, सब कुछ जान गए। तर्हि सर्वं किम् अस्ति, सब कुछ क्या है, वो तो सर्वं ज्ञातम् इति चेत् सर्वं किम् अस्ति इत्यपि अ, अ, तत्र ये किमपि तेषाम् अस्ति, तादृशाः न सन्ति। बहवः छात्राः एक्स्पेरिमेण्ट् द्वारा ते प्रयोगं कुर्वन्तः सन्ति, तस्य दुष्परिणामं दृष्ट्वा किञ्चित् कालानन्तरं तत् जनरेशन् अथवा तस्य अग्रिमं जनरेशन् किमपि तत् परिष्कारं कर्तुं प्रयासं करोति, दुष्परिणामाः तत्र समागच्छन्ति, एवमपि अस्ति। तर्हि किमस्ति, एतत् प्राणानाञ्च प्रदानञ्च, लोभादीनांच स्तंभनम, लोभादियों को स्तंभन करना, लोभादि को हटा देना, इंद्रियाणां स्तंभनम च, बुद्धि स्तंभनमेव च, बुद्धि को स्तंभन करना। एवं ब्रह्म वैवर्त पुराणे एवं सिद्धीनां विषये उच्यते।
एतत् सर्वं सिद्धयः ये ये सन्ति सः सिद्धः इति उच्यते इति चिन्तयामः। अधुना सिद्धः इति शब्दस्य पुनः एवमपि अर्थः अस्ति, यथा कोर्ट् मध्ये एतत् सिद्धमस्ति, दिस् इस् प्रूव्ड् इति, प्रूफ्, प्रूव्ड् इति, तदपि सिद्धः। यथा प्रूव् सिद्धशब्दस्य एतादृश अर्थाः लब्धाः। पुनः अग्रे सिद्धिः इति द्वयमपि वयं दृष्टवन्तः, सिद्धि और सिद्धा दोनों नामों के बारे में हमने देख लिया। एतत् सिद्धिः अपि स एव, सिद्धोऽपि स एव इति, वही सिद्ध है वही सिद्धि है। सिद्धि द्वारा सिद्ध भवितुम् अर्हति खलु, अतः आम्। सिद्धिद्वारा सिद्धः भवति, हा। यदा सिद्धः भवति स एव इति। तर्हि सः कथं भोजनवत् सिद्धः अस्ति वा इति चिन्तयामः चेत्, हाँ सः सिद्धः अस्ति। किमर्थं सिद्धः? उसको बनाना नहीं है, वो तो बन गया है। इत्युक्ते परमात्मा गॉड को मनुष्य को गॉड क्रिएट किया या गॉड को मनुष्य ने क्रिएट किया? अ? एवमपि प्रश्नं पृच्छन्ति। इत्युक्ते देवमेव मनुष्याः एव दैवं तत्र सृष्टवन्तः, अथवा परमात्मा इति किमपि कल्पयित्वा ते एव सृष्टिं कृतवन्तः तस्य इत्येवं वचनानि श्रूयते। किन्तु सः सिद्धः अस्ति, आल्रेडी ही इस् मेड्। तत्र किमपि सिद्धं कर्तव्यम् इति नास्ति, साध्यं नास्ति। साध्यः इत्युक्ते एवं साध्यमस्ति, ऐसे उसका ज्ञान ज्ञान साध्य होना चाहिए, ऐसा कहा जा सकता है। किंतु सः सिद्धः अस्ति, इतोपि केनापि साधनेन अथवा अविद्यमानं विद्यमानं करोमि, नहीं जो नहीं है उसको है ऐसा मैं बना दूंगा, ऐसा भी नहीं हो सकता है। तर्हि एतत् सर्वम् अस्ति सिद्धः। पुनः सिद्धः इत्युक्ते सः प्रूव्ड अस्ति, उसको प्रूफ प्रूफ करो परमात्मा है। एवं कश्चन पृच्छति, प्रूफ करो, प्रूफ क्या है, परमात्मा है इति तत्र वदति। तत्र प्रूव्ड अस्ति इति कस्मै प्रूव्ड इति, सिद्धः इत्येव तत्र उत्तरम् अस्ति। कथम् इति विचिन्त्य तत्र चिन्तनीयम्, एकवारं तद्विषये चिन्तयामः। सः प्रूव्ड अस्ति, मेड्, सः सिद्धः अस्ति, तस्य अस्तित्वमपि सिद्धमस्ति, सः अस्ति इत्यपि सिद्धः अस्ति। पुनः सः सिद्धिं प्राप्तः अस्ति, उसको सिद्धिवान है वो, अथवा सिद्ध, सिद्ध वही है इस पृथ्वी में, जो भी सिद्ध है वही सिद्ध है, कोई और नहीं। एवं तत्र बहुविध चिन्तनं कर्तव्यमस्ति एतद्विषये, पर्याप्तं नास्ति सिद्धः सिद्धिः इति विषये। पुनः सर्वादिः इति अग्रे अस्ति, तत्सर्वम् अनन्तरं पश्यामः। सर्वादिः अच्युतः। कृष्णार्पणमस्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीकृष्णार्पणमस्तु। धन्यवाद।